ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. అపవిత్రః పవిత్రో వా సర్వావస్థాంగతోపి వా యస్మరేత్ పుండరీకాక్షం స బాహ్యాభ్యంతరశుచిః. కేశవాయ స్వాహా, నారాయణాయ స్వాహా, మాధవాయ స్వాహా, గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః, హృషీకేశాయ నమః, పద్మనాభాయ నమః, దామోదరాయ నమః, సంకర్షణాయ నమః, వాసుదేవాయ నమః, ప్రద్యుమ్నాయ నమః, అనిరుద్ధాయ నమః, పురుషోత్తమాయ నమః, అధోక్షజాయ నమః, నారసింహాయ నమః, అచ్యుతాయ నమః, జనార్దనాయ నమః, ఉపేంద్రాయ నమః, హరయే నమః, శ్రీకృష్ణాయ నమః. ఓం కేశవాయ స్వాహా, ఓం నారాయణాయ స్వాహా, ఓం మాధవాయ స్వాహా, ఓం గోవిందాయ నమః, ఓం విష్ణవే నమః, ఓం మధుసూదనాయ నమః, ఓం త్రివిక్రమాయ నమః, ఓం వామనాయ నమః, ఓం శ్రీధరాయ నమః, ఓం హృషీకేశాయ నమః, ఓం పద్మనాభాయ నమః, ఓం దామోదరాయ నమః, ఓం సంకర్షణాయ నమః, ఓం వాసుదేవాయ నమః, ఓం ప్రద్యుమ్నాయ నమః, ఓం అనిరుద్ధాయ నమః, ఓం పురుషోత్తమాయ నమః, ఓం అధోక్షజాయ నమః, ఓం నారసింహాయ నమః, ఓం అచ్యుతాయ నమః, ఓం జనార్దనాయ నమః, ఓం ఉపేంద్రాయ నమః, ఓం హరయే నమః, ఓం శ్రీకృష్ణాయ నమః. ఓం మానస్తోకేతనయే మన ఆయుషి మానో గోషు మానో అశ్వేషు రీరిషః వీరాన్మానో రుద్రభామితో బధిర్ హవిష్మంతో నమసా విధేమతే. అగ్నిరితి భస్మ, జలమితి భస్మ, స్థలమితి భస్మ, వ్యోమేతి భస్మ, సర్వగుంహవమితి భస్మ. ప్రణవస్య పరబ్రహ్మర్షిః పరమాత్మా దేవతా దైవీ గాయత్రీ ఛందః ప్రాణాయామే వినియోగః. ఓం భూః, ఓం భువః, ఓం సువః, ఓం మహః, ఓం జనః, ఓం తపః, ఓం సత్యం, ఓం తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఓం ఆపో జ్యోతిరసో అమృతం బ్రహ్మ భూర్భువస్సువరోం మమోపాత్త సమస్త దురితక్షయద్వారా శ్రీపరమేశ్వర ప్రీత్యర్థం సాయం సంధ్యాం ఉపాసిష్యే. ఓం ఆపోహిష్ఠామయో భువః తాన ఊర్జే దధాతన మహేరణాయ చక్షసే యో వశివతమోరసః తస్య భాజయతే హనః ఉషతీరివ మాతరః తస్మా అరంగమామవః యస్య క్షయాయ జిన్వథ ఆపో జనయథా చనః. ఓం అగ్నిశ్చ మామన్యుశ్చ మన్యుపతయశ్చ మన్యుకృతేభ్యః పాపేభ్యో రక్షంతాం యదన్హా పాపమకార్షం మనసా వాచా హస్తాభ్యాం పద్భ్యాముదరేణ శిష్ణా అహస్తదవలుంపత్. యత్కించ దురితం మయి ఇదమహం మామమృతయోనౌ సత్యే జ్యోతిషి జుహోమి స్వాహా. ఓం కేశవాయ స్వాహా, ఓం నారాయణాయ స్వాహా, ఓం మాధవాయ స్వాహా, ఓం గోవిందాయ నమః.
ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ अधोक्षदाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः ॐ दधिक्राव्णो अकारचञ्जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रण आयोगुंसितारिषत आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा जनः ॐ द्रुपदादिवमुञ्चत द्रुपदादिवेन्मुमुचानः स्विन्नस्नात्वे मलादिवा पोतं पवित्रेणेवाज्यम् आपशुन्धन्तु मैनसः ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ अधोक्षदाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः ॐ विश्वामित्रऋषिः गायत्री छन्दः सविता देवता सूर्यार्घ्यप्रदाने विनियोगः ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ असावादित्यो ब्रह्मा ॐ भूस्तर्पयामि ॐ भुवस्तर्पयामि ॐ सुवस्तर्पयामि ॐ महस्तर्पयामि ॐ जनस्तर्पयामि ॐ तपस्तर्पयामि ॐ सत्यन्तर्पयामि ऋग्वेदन्तर्पयामि यजुर्वेदन्तर्पयामि सामवेदन्तर्पयामि अथर्वणवेदन्तर्पयामि इतिहासपुराणानि तर्पयामि ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ अधोक्षदाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः ॐ जनार्दनाय नमः ॐ उपेन्द्राय नमः ॐ हरये नमः ॐ श्रीकृष्णाय नमः ॐ केशवाय स्वाहा ॐ नारायणाय स्वाहा ॐ माधवाय स्वाहा ॐ गोविन्दाय नमः ॐ विष्णवे नमः ॐ मधुसूदनाय नमः ॐ त्रिविक्रमाय नमः ॐ वामनाय नमः ॐ श्रीधराय नमः ॐ ऋषिकेशाय नमः ॐ पद्मनाभाय नमः ॐ दामोदराय नमः ॐ सङ्कर्षणाय नमः ॐ वासुदेवाय नमः ॐ प्रद्युम्नाय नमः ॐ अनिरुद्धाय नमः ॐ पुरुषोत्तमाय नमः ॐ अधोक्षदाय नमः ॐ नारसिंहाय नमः ॐ अच्युताय नमः
ॐ जनार्दनाय नमः। ॐ उपेन्द्राय नमः। ॐ हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ श्रीगुरुभ्यो नमः। परमगुरुभ्यो नमः। परमेष्टिगुरुभ्यो नमः। ॐ गङ्गुरुभ्यो नमः। गङ्गणपतये नमः। दुन्दुर्गायै नमः। क्षं क्षेत्रपालाय नमः। सं सरस्वत्यै नमः। पं परमात्मने नमः। प्रणवस्य परब्रह्म ऋषिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ओमापो ज्योतिरसो अमृतं ब्रह्म भूर्भुवस्सुवरो ॐ ममोपात्ता समस्त दुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थं सायं गायत्री जपं करिष्ये। तत्सवितुर्ब्रह्मात्मने अङ्गुष्ठाभ्यां नमः। वरेण्यं विष्णुवात्मने तर्जनीभ्यां नमः। भर्गो देवस्य रुद्रात्मने मध्यमाभ्यां नमः। धीमहि ईश्वरात्मने अनामिकाभ्यां नमः। धियो यो नः सदाशिवात्मने कनिष्ठिकाभ्यां नमः। प्रचोदयात् सर्वात्मने करतलकरपृष्ठाभ्यां नमः। ॐ तत्सवितुर्ब्रह्मात्मने हृदयाय नमः। वरेण्यं विष्णुवात्मने शिरसे स्वाहा। भर्गो देवस्य रुद्रात्मने शिखायै वषट्। धीमहि ईश्वरात्मने कवचायुहम्। धियो यो नः सदाशिवात्मने नेत्रत्रयाय वौषट्। प्रचोदयात् सर्वात्मने अस्त्राय फट्। भूर्भुवस्सुवरोमिति दिग्बन्धः। अथ ध्यानम् मुक्ता विद्रुमहे मणिरथवलच्छायैर्मुखैस्त्रीक्षणैः युक्तामिन्दुकलानिबद्धरत्नमुकुटान् तत्त्वार्थवरुणात्मिका गायत्रीं वरदाभयाङ्कुशकशा शुभ्रं कपालं गदा शङ्खं चक्रमथारविन्दयुगळम् हस्तैर्वहन्तीं भजे। ओमित्येकाक्षरं ब्रह्म अग्निर्देवता ब्रह्म इत्यार्षं गायत्रं छन्दं परमात्मं स्वरूपं सायुज्यं विनियोगम् आयातु वरदा देवी अक्षरं ब्रह्म संहितं गायत्रीं छन्दसा मातेदं ब्रह्म जुषस्व मे यदह्नात् कुरुते पापं तदह्नात् प्रतिमुच्यते यद्रात्र्यात् कुरुते पापं तद्रात्र्यात् प्रतिमुच्यते। सर्ववर्णे महादेवी संध्या विद्ये सरस्वती ओजोसि सहोसि बलमसि भ्राजोसि देवानां धामनामासि विश्वमसि विश्वायुः सर्वमसि सर्वायुः रविभूरोम गायत्रीमावाहयामि सावित्रीमावाहयामि सरस्वतीमावाहयामि छन्दर्षीणावाहयामि श्रियमावाहयामि। गायत्र्या गायत्री छन्दो विश्वामित्रर्षस्सविता देवताग्निर्मुखं ब्रह्मा शिरो विष्णुर्हृदयगुं रुद्रशिखा पृथिवी योनिः प्राणापानो व्यानो दान उदानः समानः सप्राण श्वेतवर्णा साङ्ख्यायन सुगोत्रा गायत्री चतुर्विगुं शत्यक्षरा त्रिपदा षट्कुक्षिः पञ्चशीर्षोपनयने विनियोगः। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपो ज्योतिरसो अमृतं ब्रह्म भूर्भुवस्सुवरोम ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ तत्सवितुर्ब्रह्मात्मने हृदयाय नमः। वरेण्यं विष्णुवात्मने शिरसे स्वाहा। भर्गो देवस्य रुद्रात्मने शिखायै वषट्। धीमहि ईश्वरात्मने कवचायुहं। धियो यो नः सदाशिवात्मने नेत्रत्रयाय वौषट्। प्रचोदयात् सर्वात्मने अस्त्राय फट्।
भूर्भुवः सुवरोमिति दिग्विमोकः अथ ध्यानम् मुक्ता विद्रुमहेमनीलधवलच्छायैर्मुखैस्त्रीक्षणैः युक्तामिन्दुकलानिबद्धरत्नमकुटां तत्त्वार्थवरुणात्मिका गायत्रीं वरदाभयाङ्कुशकशा शुभ्रं कपालं गदा शङ्खं चक्रमथारविन्दयुगळम् हस्तैर्वहन्तीं भजे। ॐ इमं मे वरुणश्रुधे हवमद्या च मृडया त्वामवस्युराचके तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशा आस्ते यजमानो हविर्भिः अहेडमानो वरुणे हवोऽध्युरशुगं समान आयुः प्रमोषीः। ॐ नमः प्रतीच्ये दिशेजाश्च देवता एतस्यां प्रतिवसन्त्येताभ्यश्च नमः नम उदेच्ये दिशेजाश्च देवता एतस्यां प्रतिवसन्त्येताभ्यश्च नमः नमः प्राच्ये दिशेजाश्च देवता एतस्यां प्रतिवसन्त्येताभ्यश्च नमः नमो दक्षिणाये दिशेजाश्च देवता एतस्यां प्रतिवसन्त्येताभ्यश्च नमः नम उदेच्ये दिशेजाश्च देवता एतस्यां प्रतिवसन्त्येताभ्यश्च नमः नमो धरायै दिशेजाश्च देवता एतस्यां प्रतिवसन्त्येताभ्यश्च नमः नमो वान्दरायै दिशेजाश्च देवता एतस्यां प्रतिवसन्त्येताभ्यश्च नमः नमो गङ्गायमुनयोर्मध्ये ये वसन्ते ते मे प्रसन्नात्मनश्चिरञ्जीवितं वर्धयन्ते नमो नमो गङ्गायमुनयोर्मुनिभ्यश्च नमो नमो गङ्गायमुनयोर्मुनिभ्यश्च नमः नमो ॐ नमो ब्रह्मणे नमो अस्त्वग्नये नमः पृथिव्यै नम ओषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः आकाशात्पतितन्तोऽयं यथा गच्छति सागरं सर्वदेव नमस्कारः केशवं प्रति गच्छति चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। अनेन सायं सन्ध्यावन्दनेन भगवान् सर्वात्मकः श्रीपरमेश्वरः प्रीयता कर्मकाले जनित सर्वविध लोप प्रायश्चित्तार्थं नामत्रय जपं करिष्ये अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युताय नमः अनन्ताय नमः गोविन्दाय नमः अच्युत अनन्त गोविन्देभ्यो नमः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः सङ्कर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः अधोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः। ॐ अप्रोक्षिते जपस्थाने शक्रो हरति तत्फलं तन्मृदं तिलकं धृत्वा ब्रह्मभूयाय कल्पते। हरिः ॐ।